ॐ नमो भगवते वासुदेवाय। अथ त्रयोदशोऽध्यायः। श्रीशुक उवाच। निशम्य वाचं वदतो मुनेः पुण्यतमां नृपौ भूयः पप्रच्छ कौरव्यौ वासुदेवकथाधृतः। विदुर उवाच। शवै स्वायम्भुवः सम्राट् प्रियः पुत्रः स्वयम्भुवः प्रतिलभ्य प्रियां पत्नीं किं चकार ततो मुने। चरितं तस्य राजर्षे राधिराजस्य सत्तमं ब्रूहि मे श्रद्दधानाय विश्वक्सेनाश्रयो ह्यसौ। श्रुतस्य पुंसां शुचिरश्रमस्य नन्वञ्जसा शूरिभिरीडितोऽर्थः। यत् तद्गुणानुश्रवणं मुकुन्द पादारविन्दं हृदयेषु येषाम्। श्रीशुक उवाच। इति ब्रुवाणं विदुरं विनीतं सहस्रशीर्षणश्चरणोपधानं प्रहृष्टरोमा भगवत्कथायां प्रणीयमानो मुनिरभ्यचष्टौ। मैत्रेय उवाच। यदा स्वभार्यया साकं जातः स्वायम्भुवो मनुः प्राञ्जलिः प्रणतश्चेदं वेदगर्भमभाषत। त्वमेकः सर्वभूतानां जन्मकृद्वृत्तिदः पिता अथापि नः प्रजानां ते शुश्रूषा केन वा भवेत्। तद्विधेहि नमस्तुभ्यं कर्मस्वीद्यात्मशक्तिषु यत् कृत्वेह यशो विश्वगमुत्र च भवेद् गतिः। ब्रह्मोवाच। प्रीतस्तुभ्यमहं तातौ स्वस्तिस्ताद्वाङ्क्षितेश्वरौ यन्निर्व्यलीकेन हृदा साधिमेत्यात्मनार्पितम्। एतावत्यात्मजैर्वीरौ कार्याह्यपचितिर्गुरौ शक्त्या प्रमत्तैर्गृह्येतौ सादरं गतमत्सरैः। शत्वमस्यामपत्यानि सदृशान्यात्मनो गुणैः उत्पाद्यशासधर्मेण गांयज्ञैः पुरुषं यजौ। परं शुश्रूषणं मह्यं स्यात् प्रजारक्षया नृपौ। भगवांस्ते प्रजाभरतुर्हृषीकेशो नुतुष्यति येषां न तुष्टो भगवान् यज्ञलिङ्गो जनार्दनः। तेषां श्रमो ह्यपार्थाय यदात्मानादृतः स्वयं। मनोरुवाच। आदेशेऽहं भगवतो वर्तेयामि वसूदनं स्थानं त्विहानुजानीहि प्रजानां मम च प्रभो। यदोकः सर्वसत्त्वानां महिमग्नामहंभसि अस्या उद्धरणे यत्नौ देवदेव्या विधीयताम्। मैत्रेय उवाच। परमेष्ठी त्वपां मध्ये तथा सन्नामवेक्षगां कथमेनां समुन्नेष्य इति दध्यौ धिया चिरं। सृजतो मे क्षितिर्वार्भिः लाभ्यमाना रसाङ्गता अथात्र किमनुष्ठेयमस्माभिः सर्गयोजितैः। यस्याहं हृदयादाशं स ईशो विदधातु मे। इत्यभिध्यायतो नाशा विवरात सहसा नघौ वराहतोको निर्गा दङ्गुष्ठपरिमाणकः। तस्याभिपश्यतः खस्थः क्षणेन किल भारतौ गजमात्रः प्रववृधि तदद्भुतमभून्महत्। मरीचिप्रमुखैर्विप्रैः कुमारैर्मनुना सह दृष्ट्वा तत्शौकरं रूपं तर्कयामास चित्रधाौ। किमैतत् शौकरव्याजं सत्त्वं दिव्यमवस्थितम्। अहो बताश्चर्यमिदं नाशायामे विनिःसृतं। दृष्टोऽङ्गुष्ठशिरोमात्रः क्षणादगण्डशिलासमः अपि स्विद्भगवानेश यज्ञो मे खेदयन्मनः। इति मीमांसतस्तस्य ब्रह्मणः सहसूनुभिः। भगवान् यज्ञपुरुषो जगर्जागेन्द्रसन्निभः ब्रह्माणं हर्षयामास
हरिस्तांश्च द्विजोत्तमान् स्वगर्जितेन ककुभः प्रतिशनयता विभुः निशम्यते घर्घरितं स्वखेद क्षयिष्णुमायामयशोकरस्य जनस्तपः सत्यनिवासिनस्ते त्रिभिः पवित्रैर्मुनयो गृह्णन् स्म तेषां शतां वेदवितानमूर्तिर्ब्रह्मावधार्यात्मगुणानुवादम् विनद्य भूयो विबुधोदयाय गजेन्द्रलीलौ जलमाविवेश उत्क्षिप्तवालः खचरः कठोरः शटाविधुन्वन् खररोमशत्वक खुराहताभ्रः शितदंष्ट्रैक्षा ज्योतिर्बभाषे भगवान् महीध्रः घ्राणेन पृथिव्याः पदवीं विजिघ्रन् प्रोडापदेशः स्वयमध्वराङ्गः करालदष्टोऽप्यकरालदृग्भ्यां मुद्वीक्ष्य विप्रान् गृणतो विशतकम् सवज्रकूटाङ्गनिपातवेग विशीर्णकुक्षिः स्तनयन्नुदन्वान् उत्सृष्टदीर्घोर्मिभुजैरिवार्तश्चुक्रोशयज्ञेश्वर पाहि मेति खुरैः क्षुरप्रदैर्दरयांस्तदाप उत पारपारं त्रिपरुरसायां ददर्शगां तत्र शुशोक्षुरग्रे यां जीवधानिं स्वयमभ्यधत्त स्वदाष्टयोदधृत्य महिं निमग्नां स उत्थितः संरुरुचैरसायाः तत्रापि दैत्यं गदया पतन्तं शुनाभसन्दीपिततीव्रमन्युः जघानरुन्धानमसह्य विक्रमं सलीलयेभं मृगराडिवाम्भसि तद्रक्तपङ्काङ्कितगण्डतुण्डो यथा गजेन्द्रो जगतिं विभिन्दन् तमालनीलं शितदन्तकोट्या क्षमामुत्क्षिपन्तं गजलीलयाङ्ग प्रज्ञाय बद्धाञ्जलयोनुवाकैर्विरिञ्चिमुख्या उपतस्थुरीशम् ऋषयौ तुः जितं जितं ते जितयज्ञभावन त्रयीं तनुं स्वां परिधुन्वते नमः यद्रौमगरतेषु निलील्युरध्वरास्तस्मै नमः कारणशूकरायते रूपं तवैतन्ननुदुष्कृतात्मनां दुर्दर्शनं देव यदध्वरात्मकम् छन्दांसि यस्य त्वचि बर्हिरोम स्वाज्यं दृशित्वं घ्रिषु चातुर्होत्रम् श्रुकतुण्ड आसीत् श्रुवैशनाशयो हृदोदरे चमसाः कर्णरन्ध्रे प्राशित्रमास्यै ग्रशने ग्रहास्तु ते यच्चर्वणं ते भगवन्नग्निहोत्रम् दीक्षानुजन्मोपसदः शिरोधरं त्वं प्रायणीयोदयनीयदष्ट्रः जिह्वा प्रवर्ग्यस्तव शीर्षकङ्क्रतोः शभ्यावशथ्यं चितयो शवोहिते सोमस्तुरेतः शवनान्यवस्थितिः संस्था विभेदास्तव देवधातवः शत्राणि सर्वाणि शरीरसन्धिस्त्वं सर्वयज्ञक्रतुरिष्टिबन्धनः नमो नमस्तेऽखिलमन्त्रदेवता द्रव्याय सर्वक्रतवे क्रियात्मने वैराग्यभक्त्यात्मजयानुभावित ज्ञानाय विद्यागुरवे नमो नमः दष्टाग्रकोट्या भगवस्त्वया धृता विराजते भूधर भूः शभूधरा यथा वनान्निः शरतो दताधृता मतं गजेन्द्रस्य शपत्रपद्मिनी त्रयीमयं रूपमिदं च शौकरं
भूमण्डलेनाथ दत्ताधृतेन ते चकास्ति शृङ्गोढघनेन भूयसा कुलाचलेन्द्रस्य यथैव विभ्रमः संस्थापयैनां जगतां शतस्थुषां लोकाय पत्नीमसिमातरं पिता विधेम चास्यैर्नमसा सह त्वया यस्यां स्वतेजोऽग्निमिवारणावधाः कः श्रद्धधेतान् यतमस्तव प्रभो रसाङ्गताया भुव उद्विबर्हणं न विस्मयोऽसौ त्वयि विश्वविस्मये यो माययेदं ससृजेति विस्मयम् विधुन्वता वेदमयं निजं वपुर्जनस्तपः सत्यनिवासिनो वयं शटाशिखोद्धूतशिवाम्बुबिन्दुभिर्विमृज्यमानाभृशमेष पाविताः स वै बत भ्रष्टमतिस्तवैष ते यः कर्मणां पारमपारकर्मणः यद्योगमाया गुणयोगमोहितं विश्वं समस्तं भगवन् विधेहिशं मैत्रेय उवाच इत्युपस्थेयमानस्तैर्मुनिभिर्ब्रह्मवादिभिः सलिलेष्वखुराक्रान्त उपाधत्तावितावनीं स इत्थं भगवानुर्विं विश्वकसेनः प्रजापतिः रसाया लीलयोन्नीता मप्सुन्यस्य ययौ हरिः य एवमेतां हरिमेधसो हरेः कथां सुभद्रां कथनीयमायिनः शृण्वेत भक्त्या श्रवयेत वोषतिं जनार्दनोऽस्यासु हृदि प्रसीदति तस्मिन् प्रसन्ने सकलाशिषां प्रभौ किं दुर्लभं ताभिरलं लवात्मभिः अनन्यदृष्ट्या भजतां गुहाशयः स्वयं विधत्ते स्वगतिं परः परां को नाम लोके पुरुषार्थसारवेत् पुरा कथानां भगवत्कथासुधाम् आपेयकर्णाञ्जलिभिर्भवापः महो विरज्येत विना नरेतरम्। ओम जय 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 श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे त्रयोदशः श्रीकृष्णार्पणमस्तु।